సౌందర్యలహరి 45వ శ్లోకం నుండి. ఆరాళై స్వాభావ్యాదలికలభసశ్రీభిరలకైః పరీతం తే వక్త్రం పరిహసతి పంకేరుహరుచిం దరస్మేరేయస్మిందసెన రుచికించల్కరుచిరే सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तवया द्वितीयं तन्मन्ये मकुटघटितं चन्द्रसकलम् विपर्यासन्न्यासादु भयमपि सम्भूय च मिदः सुधालेपस्यूते परिणमतिराकाहिमकरः ब्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे आहाः सूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलिता हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ते दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नामव्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चं तौ दृष्ट्वा तव नवरसास्वादतरलाम् असूयासंसर्गादलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्नं गरुत इव पक्ष्मानि दधति पुराम्भेत्तुश्चित्तप्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तवाकर्णाकृष्टस्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलां जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरताम्
रजः सत्त्वं विप्रतम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदः सोनो गङ्गातपनतनयेति ध्रुवममुम् त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहो संतो धरणिधरराजन्यतनये त्वदुन्मेषाख्यातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषा सफरिकाः इयं च श्रीर्भक्तच्छदपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्रागीयस्यादरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः अरालं ते पालियुगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चिनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गाव्यसङ्गो दिशति शरसन्धानधिषणां स्फुरद्गण्डाभोगप्रतिफलिततटाङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य द्रुह्यत्यवनिरथमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिरामृतलहरी कौसलहरीः पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगनो जनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशस्तु हिनगिरिवंशध्वजपटित्वदीयोऽह्नेदीयफलतु फलमस्माकमुचितं वहन्त्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिरदः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितं
तुलामध्यारोढुं कदमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबताम् चकोरानामासीदातिरसतया चक्षुजडिमा अतस्ते सीतां सौरमृतलहरीमम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं पत्युर्गुणगणकदाम्रेण जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदच्छविमयी सरस्वत्या मूर्ति परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैकवचभिः त्रिवृत्तैश्चण्डांसे त्रिपुरहरनिर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी निचूलयति चोलेन निपृतं कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरिसेनोदस्तं मुहुरदरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कदं कारं भ्रूमस्तव चिबुकमौपम्यरहितम् भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियं स्वतः श्वेताकाला गुरुबहुलजम्बालमलिना मृणालीलानित्यं वहति यदधोहारलतिका गले रेकास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानन्दप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणालीं मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवः स्तौति वदनैः नकेभ्यः सन्त्रस्यन् प्रथममधनादन्धकरिपोश्चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवलिलिङ्गारागं विहसताम् कराणां ते कान्तिं कथय कथयामः कदमु मे
कयाचित्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडलक्ष्मी चरणतललाक्षारसचनं समं देवी स्कन्दद्विपवदनपीतं स्तनयुगम् तवेदं नः केदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जडिति अमूते वक्षोजावमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितवधूसङ्गरसिकौ कुमारावत्यापि विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्भिरामदनुजकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्तः सबलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानां जननि कमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभिसरसीकृतसङ्गो मनसि जहा समुत्तस्ता तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिं दीतनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्तादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमा प्रविशदि वनाभिं कुहरिणीं स्थिरो गङ्गावर्तस्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धैर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारीतिलकशनकैस्तुट्यत इव चिरं ते मध्यस्या त्रुटिततटिनीतिरतरुणा समावस्थास्तें नो भवतु कुशलं शैलतनये कुचौ सत्यः स्विद्यत्तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता
तवत्रातुं भङ्गादलिमिति वलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवलीवल्लिभिरिवा गुरुत्वं विस्तारं क्षितिधरपतेः पार्वती निजान्नितं पादाच्छित्या त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं बप्रार्थारस्तगयति लघुत्वं नयति च हरीन्द्राणां सुण्डान् कनककदलीकाण्डपटले मुभाभ्यामुरुभ्यामुभयपि निर्जित्य भवति सुवृत्ताभ्यां पत्यो प्रणतिकटिनाभ्यां गिरिसुते विदिग्ध्ये जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविसिको बाढमकृता यदग्रे दृश्यन्ते दशशरफलाः पादयुगले नखाग्रच्छत्मानः सुरमकुटशानैकशिशिताः श्रुतीनां मूर्धानो दधति तव यौसे करतया ममाप्येतौ माता शिरसि दयया धेहि चरणौ ययोः पाद्यं पादाः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयो स्तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यं तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकं केलितरवे मृषा कृत्वा गोत्रस्खलनमधवैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते छिदादन्तः शल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुना हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्रानं निशिचरमभागे च विशदो वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किं पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटीकर्परतुलां कथं वा बाहुभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशदि दयमानेन मनसा नकैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसतैव ते चण्डीचरणौ फलानि स्वस्तेभ्यः
किसलयकराग्रेण ददताम् दरिद्रेभ्यो भद्रां श्रियमनिसमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिसमासानुशत्रुषीम् अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तभकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्शरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलं तस्ते केलं भवनकलहं सा न जहति अतस्तेषां शिक्षां सुभगमनिमञ्जीररनितम् चलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे भृशं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरीरजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततः स्वच्छरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तदा ह्येते नीता शतमकमुका सिद्धिमतुलाम् तव द्वारोपान्तस्थितिभिरनिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमातृतनयां तुरीया कापि त्वं दुरधिगमनि सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकानामपि च कविताकारणरूपं
मया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विरहते रते प्रातिव्रत्यं शिथिलयति रम्येन वपुषा चिरं जीवन्नेव क्षिपितपशुपाशव्यतिकरः परानन्दाभिज्ञं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वार्भिस्तव जननि वाचां स्तुतिरियम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतकृतौ सौन्दर्यलहरी सम्पूर्णम्।